पर्याप्तुम् अर्हति मनः वै इमां सद्यः पर्याप्तुमिति पर्याप्तुम् अर्हति मनः परिभवितुमिति परिभवितुम् अथा ब्रह्मा वदन्ते परिमिता इति परिमिताः वै रचः परिमितानि इति परिमितानि सामान्ये परिमितानि इति परिमितानि यजोगुंषि यथा एतस्य एव अन्तः नास्ति गतो ब्रह्मा तत् प्रतिगृणत इति प्रतिगृणते इति चक्षिता सः प्रतिगर इति प्रतिगरः ब्रह्मवादिनः इति ब्रह्मवादिनः वदन्ते किं द्वादशाहस्येति द्वादशाहस्य प्रथमेन अह्ना ऋत्विजां यजमानः वृन्ते इति तेजः इन्द्रियम् इति किं द्वितीयेन इति प्राणानिति अनानन्नाद्यमित्यन्नाद्यम् इति किं तृतीयेन इति तेजिमान् लोकान् इति किं चतुर्थेन इति चतुष्पद इति चतुःपदः पशून् इति किं पञ्चमेन इति पञ्चाक्षरामिति पञ्चाक्षरां पङ्क्तिम् इति किं षष्ठेन इति षट् ऋतून् इति किं सप्तमेन इति सप्तपदामिति सप्तापदां षट्पदीम् इति किं अष्टमेन इति अष्टाक्षरामित्यष्टाक्षरां गायत्रीम् इति किं नवमेन इति त्रिवृतमिति त्रिवृतं स्तोमम् इति किं दशमेन इति दशाक्षरामिति दशाक्षरां विराजमिति विराजम् इति किम् एकादशेन इति एकादशाक्षरामित्येकादशाक्षरां त्रिष्टुभम् इति किं द्वादशेन इति द्वादशाक्षरामिति द्वादशाक्षरां जगतीम् इति एतावत् वै अस्ति यावत् एतत् यावत् एव अस्ति तत् येषां वृन्ते एषः वै आप्तः द्वादशाः इति द्वादश अहः यत् त्रयोदश रात्र इति त्रयोदश रात्रः समानं हि एतत् अहः यत् प्रायणीय इति प्रायणीयः च इत्यतु अयनीयः च त्र्यति रात्र इति यतिरात्रः भवति त्रयः इमे लोकाः येषां लोकानां नाथ्यै प्राण इति प्राणः वै प्रथमः अतिरात्र इत्यति रात्रः व्यान इति व्यानः द्वितीयः तृतीयः प्राणापानो दानेष्विति प्राणापान उदानेषु एव अन्नाद्यैत्यन्नाद्ये प्रतीति तिष्ठन्ति सर्वम् आजुह्यन्ति ये एवं विद्वांसः त्रयोदश रात्रमिति त्रयोदश रात्रम् तत् आहुः वाक् वै एषापि तते दिवि तथा यत् द्वादशाः इति द्वादश अहातां वीति यत् मध्ये अतिरात्रमित्यति रात्रं कुर्युः उपदासुकेत्युपादासुका गृहपतेरिति गृहपतेः वाक् स्यात् उपरिष्टात् महाव्रतमिति महाव्रतं कुर्वन्ति सन्ततामिति सन्ततामेवा वाचं न वेति रुन्धते अनुपदासुकेत्यनुपादासुका गृहपतेरिति गृहपतेः वाक् भवते पशवः वै छन्दः माह अन्नं महाव्रतमिति महाव्रतं यत् उपरिष्टात् छन्दोमानामिति छन्दहमानां महाव्रतमिति महाव्रतं कुर्वन्ति पशुषु च एव अन्नाद्यैत्यन्नाद्ये च प्रतीति तिष्ठन्ति आदित्याः अकामयन्ता उभयोः लोकयोः रुध्नयाम इति ते एतं चतुर्दश रात्रमिति चतुर्दश रात्रम् अपश्यन्नोतं नेति अहरन्नो तेन ततः वै ते उभयोः लोकयोः आर्धुमन्नो अस्मिन् च अमुष्मिन्नु च ये एवं विद्वांसः चतुर्दश रात्रमिति चतुर्दश रात्रं मासते उभयोः एव लोकयोः रुध्नवन्ति अमुष्मिन्नु च चतुर्दश रात्र इति चतुर्दश रात्रः भवति सप्ता ग्राम्याः ओषधयः सप्ता आरण्याः उभयीषाम् अवरुध्या इत्यवरुध्ये यत् पराचीनानि पृष्ठानि भवन्ति अमुमेव लोकम् अभीति जयन्ति यत् प्रतीचीनानि पृष्ठानि भवन्ति इममेव तैः लोकम् अभीति जयन्ति त्रयस्त्रिपुंशामिति त्रयः मध्यतः स्तोमौ भवतः साम्राज्यमिति साम्राज्यम् एव गच्छन्ति अधिराजा विद्यधिराजौ भवतः अधिराजा इत्यधिराजाः एव भवन्ति अधिरात्रा विद्यधिरात्रौ अभितः भवतः परिगृहीत्या इति परिगृहीत्यै प्रजापतिरिति प्रजापतिः सुवर्गमिति सुवहकं लोकम् मैतूतं देवाः अन्विति आयन्नोतान् आदित्याः च पशवः च अन्विति आयन्नोतानु देवाः पुरन्नु उपाजी विस्मेत्युपाजी विस्माते इमे अन्वाग्मन्नित्यनु आग्मन्नु इति तेभ्यः एतं चतुर्दश रात्रमिति चतुर्दश रात्रं प्रतीति औहन्नुते आदित्याः पृष्ठैः लोकं नेति आरोहन्नु त्रियहाभ्यामिति त्रियहाभ्याम् अस्मिन् लोके पशून् प्रतीति औहन्नु पृष्ठैः आदित्याः अमुष्मिन्नु लोके आर्धवन् त्रियहाभ्याम् अस्मिन् लोके ये एवं विद्वांसः चतुर्दश रात्रमिति चतुर्दश रात्रं मासते उभयोः एव लोकयोः रुध्नवन्ति अस्मिन् च अमुष्मिन्नु च पृष्ठैः एव अमुष्मिन्नु लोके रुध्नवन्ति त्रियहाभ्याम् अस्मिन् लोके ज्योतिः गौः आयुः इति त्रियः इति त्रियः भवति इयं वा ज्योतिः अन्तरिक्षं गौः असौ आयुः इमान् एव लोकान् अभ्यारोहन्ति इत्यभियारोहन्ति यत् अन्यतः पृष्ठानि स्युः विविधमिति विविधं स्यात् मध्ये पृष्ठानि भवन्ति सविवधत्वायेति सविवधात्वाय ओजः वै वीर्यं ओजः एव वीर्यं मध्यतः दधते बृहद्रथन्तराभ्यामिति बृहद्रथन्तराभ्यां यन्ति इयं वा असौ बृहदाभ्याम् एव यन्ति यतो इति अनयोः एव प्रतीति तिष्ठन्ति एते इति वै यज्ञस्य अञ्जसायनी इत्यञ्जसा अयनी श्रुति इति ताभ्याम् एव लोकं यन्ति पराञ्चः वै एते सुवर्गमिति सुभागं लोकम् अभ्यारोहन्ति इत्यभियारोहन्ति ये पराचीनानि पृष्ठानि उपयन्ति इत्युपायन्ति प्रत्यङ्गु त्रियः इति त्रियः भवति ध्या इति प्रति अवरूढे यतो
यथो इति प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोः लोकयोः ऋद्ध्वा उदिति तिष्ठन्ति चतुर्दशेति चतुः दश एताः तासां याः दश अक्षरा विराडिति वीरादन्नं विराडिति वीराड् विराजेति वीराजा एवान्नाद्यमित्यन्नाद्यं न वेति रुन्धते याः चतस्रः दिशः दिक्षु एवाप्रतीति तिष्ठन्ति अतिरात्रा विद्यति रात्रौ अभितः भवतः परिगृहीत्या इति परिगृहीत्यै इन्द्रः वै सदृङ्गिति सादृङ्ग देवताभिः आसीतु सः न व्यावृतमिति व्यावृतम् अगच्छतु सः प्रजापतिं नुपेति अधावतो तस्मै एतं 15 रात्रमिति 15 रात्रं प्रेति अयच्छतु तं मेति अहरतो तेन अयजता ततः वै सः अन्याभिः देवताभिः व्यावृतमिति व्यावृतम् अगच्छतु ये एवं विद्वांसः 15 रात्रं मासते व्यावृतमिति व्यावृतम् एव पाप्मना भ्रातृव्येन गच्छन्ति ज्योतिः गौः आयुः इति त्रियः इति त्रिअः भवति इयं वावा ज्योतिः अन्तरिक्षं गौः असौ आयुः एषु एव लोकेषु तिष्ठन्ति असत्रं वै एतदयत् अछन्दोममित्य छन्दः मम यत् छन्दोमा इति छन्दः माः भवन्ति तेन सत्रं अवेति रुन्धते पशून् छन्दोम इति छन्दः मयि ओजः वै वीर्यं पृष्ठानि पशवः छन्दोमा इति छन्दः माः एवा वीर्ये पशुषु प्रतीति तिष्ठन्ति 15 रात्र इति 15 रात्रः भवति 15 इति 15 वज्रः वज्रम् एवा भ्रातृयेभ्यः प्रेति हरन्ति अद्रात्रा विच्यते रात्रौ अभितः भवतः इन्द्रियस्य परिगृह्य प्रजाया इति प्राजायै पशूनां परिगृहीत्या इति परिगृहीत्यै इन्द्रः वै शिथिलः इव प्रतिष्ठित इत्यप्रतिष्ठितः आसीतु सः असुरेभ्यः अभिभेतु सः प्रजापतिमिति प्रजापतिमुपेति अधावतु तस्मै एतं 15 रात्रं वज्रं प्रेति अयच्छतु तेन असुरान् पराभाव्येति पराभाव्य विजित्येति विजित्य श्रियम् अगच्छतु अग्निष्टुतेत्यग्निस्तुता पाप्मानं निरिति अदहत 15 रात्रेण ओजः बलम् इन्द्रियं वीर्यम् आत्मन् अधत्ता ये एवं विद्वांसः 15 रात्रमिति 15 रात्रं मासते भ्रातृव्यान् एव पराभाव्येति पराभाव्य विजित्येति विजित्य श्रियं गच्छन्ति पाप्मानं निरिति दहन्ते 15 रात्रेणेति 15 रात्रेण ओजः बलम् इन्द्रियं वीर्यम् आत्मन्न दधते एताः एव पशव्याः 15 वै अर्धमासस्येत्यर्धमासस्य रात्रयः अर्धमासश्चैत्यर्धमासाशः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरं पशवः अनुप्रेति जायन्ते तस्मात् पशव्याः एताः एव सुवर्ग्या इति सुभाग्याः 15 इति 15 वै अर्धमासस्य रात्रयः अर्धमासश्चैत्यर्धमासाशः संवत्सर इति संवत्सरः आप्यते संवत्सर इति संवत्सरः सुवर्ग इति सुभागः लोकः सुवर्ग्या इति सुभाग्याः ज्योतिः गौः आयुः इति त्रियः इति त्रिअः भवति इयं वावा ज्योतिः अन्तरिक्षं गौः असौ आयुः इमानेव लोकान् यत् अन्यतः पृष्ठानि स्युः विविधमिति विविधं स्यात् मध्ये पृष्ठानि भवन्ति स विवधत्वायेति स विवधात्वाय ओजः वै वीर्यं पृष्ठानि ओजः एव वीर्यं बृहद्रथन्तराभ्यामिति बृहद्रथन्तराभ्यां यन्ति इयं वावा रथन्तरमिति रथन्तरम् असौ बृहद् आभ्यामेव यन्ति यथो इति अनयोः एव प्रतीति तिष्ठन्ति एते इति वै अंजसायनी चंजसायनी श्रुति इति ताभ्याम् एव सुवर्गमिति सुभागं लोकं यन्ति पराञ्चः वै एते सुभागं लोकम् अभ्यारोहन्ति इत्यभि आरोहन्ति ये पराचीनानि पृष्ठानि उपयन्ति इत्युपायन्ति प्रत्यङ् त्रियः इति त्रिअः भवति भ्या इति प्रति अवरूढी यथो इति प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोः लोकयोः ऋद्ध्वा उदिति तिष्ठन्ति 15 इति 15 एताः याः दशाक्षरेति 10 अक्षरा विराडिति वीराडन्नं विराडिति वीराड् विराजेति वीराजा एवाद्यमित्यन्नाद्यं नवेति रुन्धते याः 15 दिशः दिक्षु एवा प्रतीति तिष्ठन्ति यद्रात्रा विद्यति रात्रौ अभितः भवतः इन्द्रियस्य प्रजाया इति प्राजायै पशूनां परिगृहीत्या इति परिगृहीत्यै समसृजा विखाने वामन्ना आवान् मत्मदाना अरा ना माहन्दा आमे द्रपर्वतं पिया वह रेजात्ना राह आवाय प्राण
ऋषन्दुहे ऋषन्दुहे ऋषोदुहे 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 सर्वादुहे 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 हाउ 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 यद्वर्ज हिरण्य स्या यद्वा वर्ज गवाम ता सत्यास्य ब्रह्मण वा चा ते नाम संसृजाम साय हाउ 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 ऋषन्दुहे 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 ऋषोदुहे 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 सर्वादुहे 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 हाउ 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 वा ये ऋषन्दुहे ऋषोदुहे ऋषोदुहे सर्वादुहे ये ऋषन्दुहे ऋषोदुहे ऋषोदुहे सर्वादुहे ये ऋषन्दुहे ऋषोदुहे ऋषोदुहे सर्वादुहे ये आहंसवर्ज्य ये हाउ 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 मन जयते मन जयते मन जयते हृदयम जयते हृदयम जयते हृदयम जयते इन्द्र जयते इन्द्र जयते इन्द्र जयते आहमजेशम् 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 हाउ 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 यद्वर्च हिरण्य स्या यद्वा वर्च गवाम ता सत्याय ब्रह्मण वा चा ते नाम संसृजाम साय हाउ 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 मन जयते मन जयते मन जयते हृदयम जयते हृदयम जयते हृदयम जयते इन्द्र जयते इन्द्र जयते इन्द्र जयते आहमजेशम् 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 हाउ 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 वा ये मन जयद्रदा यम जयदिन्द्र जयदाहमजेशम् ये मन
जयद्रदा यमजयदिन्द्र जयदाहमजेशं ये मनः जयद्रदा यमजयदिन्द्र जयदाहमजेशं ये आहंसवर्ज्य ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तक्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। కంటి శుక్రవారము కడియలేడింట అంటి అలమేలు మంగ అండనుండే స్వామిని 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 సొమ్ములన్నీ
చక్కని తల్లికి చాంగుబల చక్కని తల్లికి చాంగుబల తన చక్కెర మూవికి చాంగుబల చక్కని తల్లికి చాంగుబల తన చక్కెర మూవికి చాంగుబల చక్కని తల్లికి చాంగుబల చక్కని తల్లికి చాంగుబల Satu helai, oh satu helai.